श्री लक्ष्मी अष्टकोत्तर स्तोत्र का पाठ करने से व्यक्ति के जीवन की सारी आर्थिक समस्याएं दूर होकर माँ लक्ष्मी की कृपा प्राप्त होती है और घर में धन धान की प्राप्ति होती है। तो चलिए हम श्री लक्ष्मी अष्टकोत्तर सतनाम स्तोत्र का पाठ करते हैं। ओम देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तर शतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं न शृणुम्। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भवसंभवां अनुग्रहपरां बुद्धिं अनघां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धासु प्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं
येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तर शतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तर शतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्थिस्वक्ष्यामि समाहितं नाशृणुम् अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भवसंभवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धा प्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेस्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः
क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमं वा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन् नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तर शतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तर शतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलापदं पद्मादिना वरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं नाशृणुम् अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भवसंभवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धासु प्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं
दासीभूत समस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद् ब्रह्मेन्द्र गंगाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्द प्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमं वा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तर शतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तर शतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिना वरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्धि स्वक्षामि समाहितं न शृणुम्। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मं शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भव संभवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धासु प्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेस्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां
विष्णुपत्नी प्रसन्नाक्षी नारायण समाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नौ दुर्गां महाकालीं ब्रह्म विष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तरशतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तरशतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलापदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोत्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं नाश्रुणुम् अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां धान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भव संभवां अनुग्रहपरां बुद्धिं अनघां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धासु प्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं
वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेस्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रियः समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इतभूतले दारिद्र्यमोचनं नाम स्तोत्रमं वा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तर शतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तर शतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोत्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं नाश्रुणुम् अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भवसंभवां अनुग्रहपरां बुद्धिं अनघां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धासु प्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं
चतुर्भुजा चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इति भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तरशतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तरशतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्धि स्वक्षामि समाहितं नाश्रुम् अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मं शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भवसंभवां अनुग्रहपरां बुद्धिं अनघां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं
पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धा सुप्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इति भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तरशतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तरशतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं नाश्रुम् अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीं
अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भव संभवाम् अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धा सुप्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तरशतनाम स्तोत्रम् देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तरशतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं नाशृणुम् अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे
त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीं। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भवसंभवाम्। अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं। पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां। पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धासु प्रसन्ना प्रसादाभिमुखीं प्रभां। नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां। नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये। त्रिकालं यो जपे विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन् नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम्। इति श्री लक्ष्मी अष्टकोत्तरशतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तरशतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्त्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं न शृणुम्। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यां भयप्रदां मणिगणे नानाविधैर्भूषितां
भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां ध्यान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां चिरोद्भवसंभवां अनुग्रहपरां बुद्धिं अनघां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धासु प्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमष्टोत्तरं शतं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्वयमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तरशतनाम स्तोत्रम्। देव्योवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारकः अष्टोत्तरशतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादिनावरातानां निधिनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोत्रेण देवी प्रत्यक्षदायकं तव प्रीत्यार्दिष्वक्ष्यामि समाहितं न शृणुम्। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता
क्लीं बीजं पद्मित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करान्यासः सः इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद्म्यहम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वधां सुधां धान्यां हिरण्यमयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोद्भवसंभवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्ममाक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धा सुप्रसन्ना प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्राचन्द्रसहोदरीं चतुर्भुजा चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करी बिल्वनिलयां वारारोहा यशस्विनीं वसुन्धरामुदारागां हारिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां निपवेश्मागतानन्दा वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्रकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवत्सलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुं शिवात्मिकां त्रिकालज्ञानसम्पन्ना नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराज तनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवं मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृतकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपे विद्वां षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्ववाप्नोत यत्नतः देवीनां सहस्रूणे पुण्यमस्तोत्तरं सदं येन श्रिये समाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं ध्रीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इत भूतले दारिद्र्यमोचनं नाम स्तोत्रमं वा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते साज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवी सर्वाभरणभूषिताम् इति श्री लक्ष्मी अष्टकोत्तर शतनाम स्तोत्रं सम्पूर्णम्।